अथ श्रीगणेशपञ्चरत्नस्तोत्रम् मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभांसुनायकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं नताधिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरेभवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तिदन्तकान्तिमन्तकान्तिकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकुन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेशपञ्चरत्नमादरेण योन्वहं त्रजल्पतिप्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूमिमभ्युपैति सोचिरात्। अथ श्रीगणेशपञ्चरत्नस्तोत्रम्। ओं तत्सत् श्रीगणपतेः अर्पणमस्तु। श्रीगणेशाय नमः। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैर्फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टेभ्यः ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीगणेशाय नमः। अथ गणपति अथर्वशीर्षम्। ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं रेतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तत्तिष्ठति सर्वं जगदिदं त्वयि लयमनिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरों गणादीन् पूर्वमुच्चर्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृद्गायत्री छन्दः
गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पाकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं चतुष्टयादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। ॐ नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। अथ श्रीगजाननस्तुतिः। देवर्षय ऊचुः गजानन नमस्तुभ्यं सर्वेषां बीजरूपिणे निर्बीजाय गणेशाय विघ्नानां पतये नमः। अनन्तायैकदन्ताय हेरम्बाय नमो नमः। चतुर्भुजाय सर्वेश सर्वपूज्याय ते नमः। सर्वसिद्धिप्रदात्रे च सूरासूरमयाय ते सिद्धिबुद्धिप्रचालाय सिद्धिबुद्धिपते नमः। अगुणाय गुणेशाय गुणरूपाय गौणिने मायामयाय मायायाश्चालकाय परात्मने सर्वादये महोदार पराक्रमपराय ते स्वानन्दवासिने तेस्तु नमः स्वानन्ददायिने योगाकाराय योगानां स्वामिने शान्तिदायिने ब्रह्मणस्पतये तेस्तु ब्रह्मणां ब्रह्मणे नमः। अनाधाराय सर्वेषाम् आधाराय नमो नमः। आदिमध्यान्तहीनायाम् आदिमध्यान्ताय ते नमः। परश्वङ्कुसहस्ताय त्रिनेत्राय महोदर नमो मूषकवाहाय मूषकध्वजिने नमः। नमो नमस्ते सकलाय धाम्ने सदा सुखानन्दकराय पात्रे जगत्सुषष्टे सकलस्य हन्त्रे गुणैर्विहीनाय गणाधिपाय विदेहरूपाय पराय भोक्त्रे बोधेन हीनाय सुसाङ्ख्यकाय सदा स्वबुद्धौ परसंस्थिताय गजात्मरूपाय नमो नमस्ते। बोधहीनं च यद्ब्रह्म तदेव गजवाचकम् गजचिह्नेन योगीन्द्राः पश्यन्ति त्वां गजाननम् यथा मुखस्य चिह्नेन ज्ञायन्ते मानवादयः तथा विदेहचिह्नेन ज्ञायसे त्वं तु योगिभिः। विदेहं गजरूपं यत् तेन ते मुखमच्यते गणेशस्य प्राप्तिकरं गजानन नमोऽस्तु ते। किं स्तवामगणाधीश यत्र वेदादिकास्तथा योगिनः शान्तिमात्पन्नास्त्वं वयं शरणं गतः। स्तुत्वा विघ्नेश्वरं ते तु प्रणेमस्तं पुनः पुनः तानुवाच गणाधीशो हर्षयन् सर्वभाववित्। गजानन उवाच स्तोत्रं भवत्कृतं देवा ईश्वरा मुनयश्च मे सर्वसिद्धिप्रदं पूर्णं भविष्यति निरन्तरम् यद्यद् इच्छति तत्तद्वै दास्यामि भक्तियन्त्रितः पठनात् श्रवणादस्य सन्तुष्टोऽहं विशेषतः वरदोऽहं वृणुतवो दास्यामि वरमीप्सितं तपसा भक्तिभावेन स्तोत्रेण तुष्टिमागतः। जय जय श्री नारद मुनिकृता गजानन स्तुतिः। ओम तत्सत् श्री गणेशार्पणमस्तु। अथ श्री एकदन्त गणेश स्तोत्रम्। मदासूरं सुशान्तं वे दृष्ट्वा विष्णुमुखाः सुराः भृग्वादयश्च मुनय एकदन्तं समाययुः प्रणम्य तं प्रपूज्यादौ पुनस्तं नेमुरादरात् तुष्टुवर्हर्षसंयुक्ता एकदन्तं गणेश्वरं देवर्षय ऊचुः सदात्मरूपं सकलादिभूतम् अमायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं यभेदभेदादिविहीनमाद्यं
हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विलासयुक्तं बिन्दुस्वरूपारचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नादात्मकं यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारम् सेवन्त आपुस्तमजं त्रिसंस्थास्तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरित एव नादस्तेनेदमेवं रचितं जगद्वै आनन्दरूपं समभावसंस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया तवैव सम्भूतमाद्यं तपसा विभातम् अनेकरूपं रजमेकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकसंस्थं सत्त्वात्मकं श्वेतमनन्तमद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेशं संसिद्धिरूपं विविधं बभूव सदेकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः सम्प्रेरितं तच्च त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं तेनैव जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदैव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः एवं च सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूर्जलमध्यसंस्थं यदाज्ञयापः प्रवहन्ति नद्यः सीमां सदा रक्षति वै समुद्रस्तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणो दिविस्थो ददाति वै कर्मफलानि नित्यम् यदाज्ञया शैलगणो चलो वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेष इलाधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञया वै सचराचरं च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदिबोधकं वै तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः श्रीग्रत्समद उवाच एवं स्तुत्वा च प्रह्लाद देवाः समुनयश्च वै तूष्णीं भावं प्रपद्यैव नन्द्रतुर्हर्षसंयुतः सतानुवाच प्रीतात्मा ह्येकदन्तस्तवेन वै जगाद तान् महाभागान् देवर्षिन् भक्तवत्सलः एकदन्त उवाच प्रसन्नोऽस्मिश्च स्तोत्रेण सूराः सर्हि गणाः किल वृणुध्वं वरदोऽहं वो दास्यामि मनसि स्थितं भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यम् इच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं लभते धनधान्यकं गजाश्वादिकमत्यन्तं राजभोगं लभे ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नॄणां भवेच्च बन्धहीनता 21 वारं च श्लोकांश्चैवैकविंशतिं पठते नित्यमेवं च दिनानि 21 न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति वै एवं तस्य वचः श्रुत्वा
प्रहृष्टा देवतर्षयः ऊचुः करपुटः सर्वे भक्तियुक्ता गजाननम्। जय जय श्री एकदन्तस्तोत्रम्। ॐ तत्सत् श्री गणेशार्पणमस्तु। अथ श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओंकार सन्निमभिभाननमिन्दुभालम् मुक्ताग्रबिन्दुममलद्युतिमेकदन्तम् लम्बोदरं कलचतुर्भुजमादिदेवम् ध्यायन्महागणपतिम् अतिसिद्धिकान्तम्। ॐ गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्जयो जयः। सुरूपः सर्वनेत्रादि वासो वीरासनाश्रयः योगादीपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदशनो बालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामब्रह्मितः कूलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामना काम मालिनी केलिलालितः अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दीकटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमननिरूपितः गुहाशयो गुहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः पुरानन्दो धनदोधरणीधरः बृहत्तमो ब्रह्मपरा ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महाजनः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभूक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थीर्तिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिर्द्विरदोद्विपरक्षकः क्षेत्राधिपः क्षमाभर्ता लयस्थो लड्डुकप्रियः प्रतिवादी मुखस्तम्भो दुष्टचित्तप्रसादनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्ना सारभूतं प्रकीर्तितं सहस्रनाम्नामाकृष्य मया प्रोक्तं मनोहरं ब्राह्मे मुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। जय जय श्री गणेश पुराणे उपासनाखंडे श्री गणपति अष्टोत्तरशतनाम स्तोत्रम्। ओं तत्सत् श्री गणपतेः अर्पणमस्तु। अथ श्री हरिद्रा गणेश कवचम्। शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्यामनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणक्रीडो नेत्रयुगं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाशश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च यूदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः। व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः
य इदं प्रपठेन्नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैरसदालापैर्यत्रायुर्व्यततामियात् ॐ तत्सत् श्री हरिद्रा गणेशस्तोत्रम् ॐ तत्सत् श्री गणेशाय अर्पणमस्तु। अथ श्री ऋणहर्ता श्री गणेशस्तोत्रम्। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्र ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे महेशस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे भास्करेण गणेशस्तु पूजितश्च विसिद्धये सदैव पार्वती पुत्र ऋणनाशं करोतु मे शशिना कान्तिसिद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्र ऋणनाशं करोतु मे पालनाय च तपसा विश्वामित्रेण पूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः अस्येवायुतसङ्ख्याभिः पुरश्चरणमीरितमः सहस्रावर्तनात् सद्यो वाञ्छितं लभते फलम् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। जय जय श्री गणेश ऋणमुक्तिस्तोत्रम् ॐ तत्सत् श्री गणेशार्पणमस्तु। अथ श्री अच्युताष्टकम् अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दनं सन्दधे विष्णवे जिष्णवे सङ्खिने चक्रिणे रुक्मिणी रागिने जानकी जानये वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने वंशिने ते नमः कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवार्जिता श्रीनिधे अच्युतानन्त हे माधवादोक्षज द्वारकानायक द्रौपदी रक्षक राक्षसक्षोभितः सीतया शोभितो दण्डकारण्यभूपुण्यताकारण लक्ष्मणेनान्वितो वानरैः सेवितो गत्स्य
अगत्य सम्पूजितो राघवः पातु माम् तेनुकारिष्टकानिष्टकुद्वेषिणां केशिहा कंसरद्वंशिकावादकः पूतनाकोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा विद्युदाद्योतवान् प्रस्फुरद्वाससं प्रौढम्भोदवत्प्रोल्लसद्विग्रहम् वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे कुञ्चितैः कुन्तलैर्भ्राजिमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषः सस्पृहं वृत्ततः सुन्दरं वेद्यविश्वम्भरं तस्य वश्यो हरिर्जायते सत्वरम् श्रीमत्शङ्कराचार्य विरचितं श्री अच्युताष्टकम् ॐ तत्सत् श्री कृष्णार्पणमस्तु। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। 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 ॐ
सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्।
ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि
तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्। ॐ सोमात्मजाय विद्महे सिंहरूपाय धीमहि तन्नो बुधः प्रचोदयात्।